आयुःकीर्तिं प्रजां ददुः। आरुषेयेनैवैनं प्रणयति। ब्राह्मण आरुषेय उद्धरे। ब्राह्मणो वै सर्वा देवताः। सर्वाभिरेवैनं देवताभिरुद्धरति। यावतीर्वै देवतास्ताः सर्वा वेदविधि ब्राह्मणे वसन्ति। तस्मात् ब्राह्मणेभ्यो वेदविभ्यो दिवे दिवे नमस्कुर्यान्नाश्लीलं कीर्तयेते ता एव देवताः प्रीणाति। प्रियाभ्या अनन्तरायाय सर्वस्तोमोतिरात्रोत्तममहर्भवति सर्वस्याप्यै जित्ये सर्वमेव तेनाप्नोति सर्वं जयति। सेवमर्पयेन्द्रावतीवपचिति विहावः। अयं होता परमेष्ठी सुवच्चाः समानानामुत्तमश्लोको अस्तु। शतञ्जीव शरदो वर्धमान इति प्रतिगमो भवति शतमिति शतं दीर्घमायुरुतरेणावर्धयन्ति शतमेनमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः। आयुर्दाग्ने हविषो जुषाणो घृतप्रतीको घृतयोनिरेति। त्वामधिकारगव्यं पितेव पुत्रमभिरक्षता दिवम्। पश्यति पुत्र पश्यति पौत्रं। प्रजया पशुभिर्मिथुनैर्जायते। एवं विदुषोऽग्निहोत्रं जुह्वति। योजैनमेवं वेदाग्नेयै यज्ञमध्वरं विश्वतः परिभूरसि। देवेषु गच्छति। सोमयास्ते मयो भुव ओदयः सन्ति दाशुषे। आभिर्नाभिता भव। मूर्धा भुवः। सोमया ते धामानि। सवितुर्वरेण्यं भर्गो देवस्य धीमहि। यो यो नः प्रचोदयात्। यच्च कृमादैव्ये जने दीनैर्दक्षैः प्रभूति पूरुषत्पदा। देवेषु च सवितर्मानुषेषु तत्त्वन्नो अत्र सुमदादनागसः। सोमयज्ञे सुकृतानां चेतन्ति सुमतीनां। दधे सरस्वती। आवीरवी कन्या चित्रायुः सरस्वती वीरपत्नी धियन्धा। छिद्रगो शरणगो सजोषा दुराधर्षं प्रणते शर्मयगो सत्। पूषागा अन्वे पुनः पूषा रक्षत्सर्वतः। पूषा वाजगो सनोतुनः। शुक्रन्ते अन्यद्यजतन्ते अन्यद्विषुरूपे अहनीद्यौरिवासी। विश्वाहि माया अवशिस्वधामो भद्रा ते पोषन्ति हरातिरस्तु। ते वर्धन्तस्वतव सोमहित्वनानाकन्तस्थुरुचक्रिरे सदः। यद्धावत्कृषणं मदच्युतं वयो न सीदन्नधिबर्हिषि प्रिये। प्रचित्तमर्कं कृणते दुराय मारुताय स्वतवसे भरध्वम्। सहागोऽसि सहसा सहन्ते रेजते अग्ने पृथिवी पथेभ्यः। विश्वे देवा विश्वे देवाः। पृथिवी इमगो सिद्धमद्यति विस्पृशम्। यज्ञं देवेषु यच्छता। मदे पितरानव्यसेभिर्गेभ्यः ऋतस्य। आनोद्या वा पृथिवी दैव्येन जनेन यातं महिमां वरुधम्। स्तोमेन बोधय समिधानो अमर्त्यम्। हव्या देवेषु नो दधत्। जवानमर्त्यौषिग्दूतश्च नो हितः। अग्निर्धिया समृण्वति। नो भवन्तु वाजे वाजे। रयमीशानो जगदस्पतिः। पूर्णेन पावनत्। राजाय उतराय ईशे धातेनं विश्वं भुवनं जयाना। माता पुत्रं यजमानाय दाता तस्मा हव्यं घृतवद्विधेम। दाता ददातु नो रयिं प्राचीं जीवातुमक्षिता। देवस्य धीमहि सुमतिगो सत्यनाथसः। दाता ददातु दाशुषे वसूनि प्रजाकामाय मीढुषे दुरोणे। विश्वे देवा अमृताः संययन्तां विश्वे देवासो अतिथिः सजोषाः। कीर्णामन्यमानो मत्यं मत्यो जोहवीमि। जातवेदो यशो अस्मासु देहि प्रजाभिरग्ने अमृततमस्या। यस्मै त्वगो सुकृते जातवेद उलोकमग्ने कृणवस्यो न। अश्विनगोसपुत्रिणं वीरवन्तं गोमन्तगो रयिन्दशते स्वस्ति। ते सुपुत्रशभसो वृत्रं कामकादयः। इन्द्रातिरिच्यते। उक्ते सोम इन्द्रं ममाद नीथे नीथे मघवानगौ सुदासः। यमेको सबाधस्य न पुत्राः समानदक्षा अवसे हवन्ने। जातवेदो विशोचसे। सोहामेव चातनः। षडोरसेन। समदृक्ष्महि। यस्मागो अग्न आगमन्तं मासकोऽसुरवर्चसा। अस्यग्ने विभावसुः। रामते सुमतावती। वामग्ने वसुमतिर्वसूनामभिप्रपञ्चे अध्वरेषु राजन्। वाजं वाजयन्तो जयेमाभिष्याममुत्सुतेर्मत्यानां। सातमं विप्रावर्धन्ति सुष्ठुतिम्। रास्वसुवीर्यम्। अयं नो अग्निर्वरिवः कृणोत्वयं मृधः पुर एतु प्रभिन्दन्। शत्रून् जयतु दुर्हृषाणोऽयं वाजं जयतु वाजसातौ। अग्निराग्निः समिध्यते कविर्गृहपतिर्यमा। जग्वास्यः। अग्ने अग्निना विप्रो विप्रेण संसता। सख्या समिध्यसे। उदग्नेषु जयस्तव विज्योतिषा। ॐ राजाय राजाय प्रप्राजायत तस्मात् तस्मादजायत प्रप्राजायत तस्मात्। जायत तस्मात् तस्मात् जागता जायत तस्मादेवैव तस्मात् जागता जायत तस्मादेव। तस्मादेवैव तस्मात् तस्मादेव यजमानो यजमान एव तस्मात् तस्मादेव यजमानः। एव यजमानो यजमान एवैव यजमानो मिथुनेन मिथुनेन यजमान एवैव यजमानो मिथुनेन। यजमानो मिथुनेन मिथुनेन यजमानो यजमानो मिथुनेन प्रप्रमिथुनेन यजमानो यजमानो मिथुनेन प्राय। प्रमिथुनेन मिथुनेन प्रजायते जायते प्रमिथुनेन मिथुनेन प्रजायते। जायते जायते प्रप्रजायते वेदो वेदो जायते प्रप्रजायते वेदः। वेदो वेदो जायते जायते वेदोऽस्मि वेदो जायते जायते वेदोऽसि। वेदोऽसि वेदो वेदोऽसि वित्तिर्वित्तिरसि वेदो वेदोऽसि वित्तिः। वित्तिर्वित्तिरस्यसि वित्तिरस्यसि वित्तिरस्यसि वित्तिरसि। वित्तिरस्यसि वित्तिर्वित्तिरसि विधेय विधेयासि वित्तिर्वित्तिरसि विधेया। विधेय विधेयास्यसि विधेयेतीति विधेयास्यसि विधेयेति। विधेयेतीति विधेय विधेयेत्याह हेति विधेय विधेयेत्याह। हेतीत्याह वेदेन वेदेनाहेतीत्याह वेदेन। वेदेन वेदेनाह वेदेन वै वै वेदेनाह वेदेन वै। वेदेन वै वै वेदेन वेदेन वै देवा देवा वै वेदेन वेदेन वै देवा। वै देवा देवा वै वै देवा असुराणामसुराणां देवा वै वै देवा असुराणाम्। देवा असुराणामसुराणां देवा देवा असुराणां वित्तं वित्तमसुराणां देवा देवा असुराणां वित्तम्। असुराणां वित्तं वित्तमसुराणामसुराणां वित्तं वेद्यं वेद्यं वित्तमसुराणामसुराणां वित्तं वेद्यम्। वित्तं वेद्यं वेद्यं वित्तं वित्तं वेद्यमविन्दन्ता विन्दन्त वेद्यं वित्तं वित्तं वेद्यमविन्दन्ता। वेद्यमविन्दन्त विन्दन्त वेद्यं वेद्यमविन्दन्त तत्तदविन्दन्त वेद्यं वेद्यमविन्दन्त तत्। तदविन्दन्ता विन्दन्त तद्वेदस्य वेदस्य तदविन्दन्ता विन्दन्त तद्वेदस्य। तद्वेदस्य वेदस्य तत्तद्वेदस्य वेदत्वं वेदत्वं वेदस्य तत्तद्वेदस्य वेदत्वम्। वेदस्य वेदत्वं वेदत्वं वेदस्य वेदस्य वेदत्वं यद्यद्यद्यद्वेदत्वं वेदस्य वेदस्य वेदत्वं यद्यत्। वेदत्वं यद्यद्यद्यद्वेदत्वं वेदत्वं यद्यद्धातुव्यस्य भ्रातुव्यस्य यद्यद्वेदत्वं वेदत्वं यद्यद्धातुव्यस्य। यद्यद्धातुव्यस्य भ्रातुव्यस्य यद्यद्यद्यद्धातुव्यस्याभिध्याये धातुव्यस्य यद्यद्यद्यद्धातुव्यस्याभिध्यायेत्। धातुर्यस्याभिध्यायेदभिध्यायेत् धातुर्यस्य भ्रातृव्यस्याभिध्यायेत् तस्य तस्याभिध्यायेत् धातुर्यस्य भ्रातृव्यस्याभिध्यायेत् तस्य। तस्य तस्याभिध्यायेदभिध्यायेत् तस्य नाम नाम तस्याभिध्यायेदभिध्यायेत् तस्य नाम। ध्यायेदित्यभिध्यायेत्। नाम नाम तस्य तस्य नाम गृह्णीयात् गृह्णीयान् नाम तस्य तस्य नाम गृह्णीयात्। नाम गृह्णीयात् गृह्णीयान्नाम नाम गृह्णीयात् तत्तद्गृह्णीयान्नाम नाम गृह्णीयात् तत्। गृह्णीयात् तत्तद्गृह्णीयात् गृह्णीयात् तदेवैव तद्गृह्णीयात् गृह्णीयात् तदेव। तदेवैव तत्तदेवास्यास्यैव तत्तदेवास्या। देवास्यास्यैवैवास्य सर्वगो। सर्वमस्यैवास्य सर्वम् अस्य सर्वगो सर्वमस्यास्य सर्वं वृङ्गे वृङ्गे सर्वमस्यास्य सर्वं वृङ्गे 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 सर्वगो सर्वं वृङ्गे घृतवन्तं घृतवन्तं वृङ्गे सर्वगो सर्वं वृङ्गे घृतवन्तं वृङ्गे घृतवन्तं घृतवन्तं वृङ्गे वृङ्गे घृतवन्तं गुलायनं गुलायनं घृतवन्तं वृङ्गे घृतवन्तं गुलायनम् घृतवन्तं कुलायनं कुलायनं घृतवन्तं घृतवन्तं कुलायनको राय राय कुलायनं घृतवन्तं घृतवन्तं कुलायनको रायः घृतवन्तमिति घृतवन्तम् कुलायनको राय राय कुलायनं कुलायनको रायस्पोषं पोषको राय कुलायनं कुलायनको रायस्पोषम् रायस्पोषं पोषको रायो रायस्पोषको सहस्रणको सहस्रणं पोषको रायो रायस्पोषको सहस्रणम् पोषको सहस्रणको सहस्रणं पोषं पोषको सहस्रणं वेदो वेदः सहस्रणं पोषं पोषको सहस्रणं वेदः सहस्रणं वेदो वेदः सहस्रणको सहस्रणं वेदो ददातु ददातु सहस्रणको सहस्रणं वेदो ददातु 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 वेदो वेदो ददातु वाजिनं वाजिनं ददातु वेदो वेदो ददातु वाजिनं ददातु वाजिनं वाजिनं ददातु ददातु वाजिनमितीति वाजिनं ददातु ददातु वाजिनमिति वाजिनमितीति वाजिनं वाजिनमित्याहाहेति वाजिनं वाजिनमित्याह इत्याह प्रप्राहेतीत्याह प्रा प्रप्राहाः प्रसहस्रगो सहस्रं सहस्रगो सहस्रं प्रप्रसहस्रं पशो पशो सहस्रं प्रप्रसहस्रं पशो। कुबेरप्रसादात् धनधान्याभिवर्धनमस्तु ते। सर्वदिग्भागे ब्रह्मा देवता ब्राह्मणप्रसादात् शत्रुक्षयं मित्रोर्जयमस्तु ते। राज्ञा सर्वादिशोषे एवं वेदास्तुतयो गिरो मे यूयं पादस्वस्तिभिः सदा नः। शोभनः शोभमानः कल्याणः। प्रतिष्ठति।